ॐ क्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भूवादयो धातवः भूवादयो धातवः सनाद्यन्ता धातवः सनाद्यन्ता धातवः आत्मादेहेशः सः धात्वा देहेशः सः नः नूर्नः इदितो नुम् धातोः इदितो नुम् धातोः ऋथयिद्धातोः ऋतयिद्धातोः पधायाश्च उपधायाश्च दोष्ट्यपूर्वस्य दोष्ट्यपूर्वस्य ऋवोरुपधाया दीर्घैकः ध्रुवोरुपधाया दीर्घैकः हलि च हलि च पधायां च उपधायाश्च प्रत्ययः प्रत्ययः परश्च परश्च आद्युदातश्च आद्युदातश्च आतो रेकाचो हलादेक्ष्या समभिहारे यम् धातोरेकाचो हलादेक्ष्या हलादेक्ष्यासमभिहारेयम् समभिहारेयम् धातुः धातोः तस्य नस्य तिप्तस्थि सिप्तस्थ विप्लस्मस्त आतां च थास् आतां दुम् इत् अहिङ् तिप्तस्थि सिप्तस्तमिप्लस्मातां च तासातां वहीमहि तिंशित् सार्वधातुकम् लिङ्क्षित् सार्वधातुकम् आर्धधातुकम् शेषः आर्धधातुकम् शेषः लिच्छ लिच्छ लिङ्गाशिषि लिङ्गाशिषि लः परस्मैपदम्
लः लः परस्मै परस्मै पदम् पदम् तङ्गानावात्मनेपदम् तङ्गानामात्मने तङ्गानामात्मने पदम् पदम् लिङ्गस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः लिङ्गस्त्रीणि त्रीणि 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 प्रथममध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान् एकशः तान् एकवचन एकवचन द्विवचन द्विवचन बहुवचन बहुवचनान् एकः एकशः पुरुष बहुवचनम् बहुषु बहुषु बहुवचनम् बहुवचनम् एकयोर्द्विवचनैकवचने द्वयोर्द्विवचने द्विवचनैकवचने एकवचने विभक्तिश्च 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 युष्मद्विपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्युपपदे समानाधिकरणे समानाधिकरणे यपि मध्यमः स्थानिन्यपि मध्यमः अस्मद्युत्तमः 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 शेषे प्रथमः शेषे शेषे प्रथमः प्रथमः अनुदातङ्गितः आत्मनेपदम् अनुदात्तङ्गितः अनुदात्तङ्गितः आत्मने आत्मनेपदम् पदम् भावकर्मणोः भावकर्मणोः पूर्ववत्सनः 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 आं प्रत्यवत् ज्ञानप्रयोगस्य आम् आ- प्रत्ययवत् प्रयोगस्य प्रयोगस्य योगस्य स्वरितङ्गितः सत्रभिप्राये क्रियापदे स्वरितज्ञितः तत्राभिप्राये कर्तव्यप्राये क्रियापदे क्रियाफले निचश्च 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 शेषात् कर्तरि परस्मैपदम् शेषात् शेषात् कर्तरि कर्तरि परस्मै परस्मै पदम् पदम् लः कर्मणि च भावे च कर्मखेभ्यः लः लः कर्मणि कर्मणि च च भावे भावे च च कर्मकेभ्यः कर्मकेभ्यः धातोः परः प्रत्ययः भवति ते प्रत्ययाः विद्यन्ते धातोः परः तेषां नाम सार्वधातुकप्रत्ययः आर्धातुकप्रत्ययः इति सार्वधातुकप्रत्ययः कः तिंशित् सार्वधातुकम् तिङ् इति 18 प्रत्ययाः ये प्रत्ययाः येषु प्रत्ययेषु चकारः इत्वर्णेन विद्यते ते अपि सार्वधातुकप्रत्ययाः इति सार्वधातुकसंज्ञा किञ्चित् सार्वधातुकम् इति सूत्रेण उक्तम् आर्धधातुकप्रत्ययः कः ये प्रत्ययाः विद्यन्ते सार्वधातुकेभ्यः भिन्नेभ्यः प्रत्ययाः ते सर्वे आर्धधातुकप्रत्ययाः तत्रापि कश्चित् प्रत्ययः अस्ति तस्य किमपि नाम नास्ति न तु सार्वधातुक तु आर्धधातुक यथा अस्माभिः दृष्टं गुप्तच्किद्भ्यः सन् इति तृतीयाध्यायस्य प्रथमपादस्य पञ्चमसूत्रं तत्र सन् वर्तते तस्य का संज्ञा तस्य का संज्ञा अस्ति कापि संज्ञा नास्ति यद्यपि सन् अस्ति तत्तु धातोः परः एव भवति तथापि तस्य कापि संज्ञा नास्ति सः एव प्रत्ययः सन् प्रत्ययः सप्ततमसूत्रे आर्धधातुकसंज्ञां प्राप्नोति
एतत् अस्माभिः दृष्टं विस्तारेण उक्तम् इति। अतः एव मया उक्तं आददातुकप्रत्ययविषये धातोः इति विहितः इति धातोः विहितः प्रत्ययः धातोः परः भवति। आर्धधातुकप्रत्ययः इत्युक्ते धातोः इति यः प्रत्ययः विहितः धातोः परः भवति सः आर्धधातुकप्रत्ययः इति आर्धधातुकसंज्ञायाः लक्षणम् उक्तम्। तदनुसारेण पञ्चमसूत्रं पश्येम चेत् तर्हि तत्र गुप्तिष्ठिद् इति एते धातवः एव, किन्तु धातुः इति न विहितः। अतः सम्प्रत्ययस्य पञ्चमसूत्रसम्प्रत्ययस्य आर्धधातुकसंज्ञा नास्ति। सार्वधातुकसंज्ञा अस्ति वा तदपि नास्ति। किञ्चित् सार्वधातुकं ततुष्य अतः अस्य कापि संज्ञा नास्ति इति दृष्टवन्तः। इदानीं संशयः अस्ति वा? सार्वधातुकः आर्धधातुकः इति समाजे स्पष्टं शरणजी। अन्तिमसूत्रं किं दृष्टं? लिक्ष्य अपि दृष्टं किल? लिक्ष्य लिङ्गाशिषि लिङ्गाशिषि इदानीं द्रष्टव्यं। लिङ्गाशिषि पश्यतु अत्र लिक्ष्य अपि तत्र ये प्रत्ययः लिट् लकारविषये ये प्रत्ययाः लकारस्य स्थाने भवन्ति इत्युक्तस्ति। तत्रापि परस्मैपदानां विषये नल्लतुस् उस्तलतुस्त इति एते प्रत्ययाः भवन्ति। आत्मनेपदप्रत्ययानां किञ्चित् परिवर्तनम् अस्ति। तत्र तातां च इति प्रत्ययः एव वर्तन्ते, किन्तु तेषां नाम आर्धधातुक तिप्तजि इति ये प्रत्ययाः लकारस्य स्थाने लिट् लकारविषये भवन्ति तेषां नाम आर्धधातुक। अतः एव लिक्ष इति अपवादत्वेन वर्तते, अपवादसंज्ञा। तद्वत् लिङ्गाशिषि अपि। लिङ्गाशिषि इत्युक्ते किम्? आशीर्लिङ् आशीः अर्थे आशिषि अर्थे यः लकारः धातोः परः विधीयते लकारस्य स्थाने ये प्रत्ययाः विधीयन्ते तेषां नाम आर्धधातुकम् इति। इदानीं लिङ्गाशिषि छन्दसि उभयता इति अस्ति। लिङ्गाशिषि किञ्चित् सार्वधातुकं तत् 113, आर्धधातुकं शेषः 114, लिक्ष 115, लिङ्गाशिषि 116। अन्तिमसूत्रम् अस्ति छन्दसि उभयता। छन्दसि विषये तत्र कोऽपि नियमः नास्ति। उभयता इत्युक्ते किम्? क्वचित् तत्र आर्धधातुक क्वचित् आर्धधातुक इति नाम, क्वचित् सार्वधातुक इति नाम। तेन किं भवति? तेन ईटागमः भवति सार्वधातुकप्रत्ययविषये अपि इति कश्चित् भेदः दृश्यते। छन्दसि कोऽपि नियमः नास्ति। छन्दसि विषये उभयता इत्युक्ते सार्वधातुकम् आर्धधातुकं च छन्दसि विषये ये नियमाः सन्ति ते सर्वे लौकिकभाषायाम् एव प्रवर्तन्ते, न तु छन्दसि विषये वेदविषये। तद्विषये चिन्ता नास्ति।
इदानीं लिङ्गाशिषि विषये लिङ्गाशिषि सूत्रं पश्यामः। आशिषि लिङ् लिङ् आशिषि अर्थे भवति धातोः परः लकारः लिङ् लकारः विद्यार्थे अपि। यदि विद्यार्थे भवति तर्हि तस्य नाम विधिलिङ्। आशिषि अर्थे विद्यते तर्हि आशीर्लिङ्। आशीर्लिङ् आशीर्लिङ् लकाराणां रूपसिद्धिः सुलभा एव। पश्यामः अनन्तरं लकार प्रत्ययानां विषये ये प्रत्ययानां ये आदेशाः भवन्ति प्रत्येकं लकारस्य तान् सर्वान् दृष्ट्वा अनन्तरं वदामि। लिङ्गाशिषि आशीर्लिङ्गलकाराणां रूपाणि कथमिति। आशीर्लिङ्गलकाररूपाणि सुलभानि एव। इदानीम् एतत् सूत्रं पश्यामः। पठतु गणेश महोदय। आशीर्लिङ् लिङ्गाशिषि आशीर्लिङ् लकारस्य तिङ् प्रत्ययाः साक्षात् आर्धधातुकाः सन्ति। इत्युक्ते तिङ् प्रत्ययः पूर्वमुक्तं तिङ् प्रत्ययः सार्वधातुकाः किल। तिङ्क्षेत् सार्वधातुकम्। आम्। किन्तु अत्र किम् उक्तं तिङ् प्रत्ययः आशीर्लिङ् लकारस्य तिङ् प्रत्ययः अर्धधातुकाः अतः अपवादम्। तत्र यद्यपि तिङ् पूर्वमुक्तं तिङ् प्रत्ययः सार्वधातुकः इति अत्र उक्तं तिङ् प्रत्ययः अर्धधातुकः इत्युक्ते अपवादः। ये प्रत्ययाः तिङ् प्रत्ययाः वर्तन्ते आशीर्लिङ् विषये तस्य नाम न तु सार्वधातुकाः किन्तु आर्धधातुकाः इति संज्ञा अपवादत्वेन एतत् सूत्रं वर्तते। अतः एतत् कृपया मर्यताम्। सर्वेषु लकारेषु विषये तिङ् प्रत्ययानां सार्वधातुकसंज्ञा नास्ति। यत्र यत्र तिङ् पठ्यते तत्र तत्र सार्वधातुकसंज्ञा इति न मन्तव्यम्। कः लकारः इति दृष्ट्वा एव वक्तुं शक्यते तिङ् प्रत्ययः सार्वधातुकं वा आर्धधातुकं वा इति। आशीर्लिङ् विषये तिङ् प्रत्ययानाम् आर्धधातुकसंज्ञा एव अस्ति न तु सार्वधातुकसंज्ञा। पठतु महोदय। तिङ्क्षित् सार्वधातुकम्। सो 34113 इत्यनेन सर्वेषां तिङ् प्रत्ययानां सार्वधातुकसंज्ञा विधीयते। अस्य अपवादत्वेन लिङ् लकारस्य आशिषि अर्थे विधीयमानाः तिङ् प्रत्ययाः वर्तमानसूत्रेण आर्धधातुकसंज्ञकाः भवन्ति। स्पष्टं वा दिनेशजी? आं शंजी। स्पष्टं वा? स्पष्टमस्ति। स्पष्टम्। अपवादत्वेन It's लिङ् अपवाद लकारस्य अपवाद to अपवाद। किञ्चित् so it's an extension of आर्धधातुकं शेषः। सम्यक् सम्यक् उक्तं। पठतु महोदय। एतत् स्मर्तव्यं यत् लिङ् लकारस्य प्रयोगः बहुषु अर्थेषु भवति, परन्तु एतेषु सर्वेषु अर्थेषु लिङ् लकारस्य तिङ् प्रत्ययाः आर्धधातुकाः न सन्ति। केवलम् आशिषि लिङ् लोटौ 33173 इत्यनेन निर्दिष्टे अर्थे एव लिङ्गलकारात् विहिताः आर्धधातुकसंज्ञकाः भवन्ति। लिङ् लकारस्य प्रयोगः बहुषु अर्थेषु भवति।
लिङ्लकारस्य लट्लकारस्य प्रयोगः कस्मिन् अर्थे भवति? लट् लकार वर्तमान वर्तमाने वर्तमाने अर्थे धातोः परः लट् भवति। लट् इति प्रत्ययः। लिङ् प्रत्ययः कस्मिन् अर्थे? विधि निमन्त्रण आमन्त्रण अधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् प्रत्ययः भवति। देश अतिसर्ग प्राप्तकालेषु अर्घे कृत्य तृतश्च शकी लिङ् आशिषि लिङ् लोटौ इति बहुषु अर्थेषु लिङ् प्रत्ययः धातोः परः भवति। तेषां विषये द्रक्ष्यामः अनन्तरम्। अतः अत्र उक्तं लिङ् लकारप्रत्ययः बहुषु अर्थेषु धातोः परः विधीयते। अतः एतेषु अर्थेषु लिङ् लकारस्य तिङ् प्रत्ययः बहुषु अर्थेषु। अतः आशिषि अर्थे यः लिङ् विधीयते तत्रैव आशिषि लिङ् तदा तत्र एव लिङ् लकारस्य आदुधातुकसंज्ञा, न तु विधि निमन्त्रण विधि अर्थे अथवा निमन्त्रण आमन्त्रण निमन्त्रण विधि इति इंजंक्षन् निमन्त्रण आमन्त्रण रिक्वेस्ट इन्विटेशन् इति बहुषु अर्थेषु लिङ् प्रत्ययः विधीयते। तस्मिन् अर्थे प्रत्ययानाम् आदुधातुकसंज्ञा नास्ति। आशिषि अर्थे एव सेन्स् ऑफ बेनेडिक्शन आशीर्वाद तदा एव आशिषि लिङ् लोटौ इति सूत्रेण तत्र आशिषि इति उक्तम्। आशिषि अर्थे यः लिङ् प्रत्ययः विधीयते धातोः परः तस्य स्थाने लकारस्य स्थाने ये प्रत्ययाः तिबादयः विधीयन्ते तेषां नाम आदुधातुक प्रत्ययः इति। तद्वदेव लोटौ अपि आशिषि लोट् अपि अस्ति। लोट् प्रत्ययः अपि विधि निमन्त्रण आमन्त्रण सम्प्रश्न इत्यर्थे प्रयुज्यते। तत्रापि आशिषि लोट् अस्ति। यदा भवतु भवतात् इति प्रथमपुरुषे एकवचने अन्यरूपं दृश्यते किल। भवतु भवतात् भवतां भवन्तु भवतात् तात इति अस्ति किल। तत्तु लोट् आशिर् लोट् रूपम्। अन्यरूपाणि आशिषि लोट् विषये समानानि एव। अतः एव आशिर् लोट् विषये काचित् चिन्ता नासीत्। रूपाणि समानानि एव। यथा विधि तथा लोट् भवति लोट् लकारः विधि लोट् तद्वत् एव आशिषि लोट् अपि। किन्तु विधिलिङ् तथा आशिर्लिङ् एतयोः मध्ये भेदाः सन्ति। विधि लोट् तथा आशिर् लोट् तयोः मध्ये भेदः अस्ति। किन्तु भेदः प्रथमपुरुष एकवचने दृश्यते, मध्यमपुरुष एकवचने एव दृश्यते। तातादिति रूपम् अस्ति। किन्तु विधिलिङ् आशिर्लिङ् तयोः मध्ये किं वक्तव्यं? विधिलिङ् तु सार्वधातुक, आशिर्लिङ् आर्धधातुक। प्रत्ययानां नाम अपि तु समानं। नामपि समानं। तत्र बहवः भेदाः सन्ति। रूपाणि भिन्नानि एव। आशिर्लिङ् लकार प्रत्ययः आर्धधातुक प्रत्ययः अतः इष्टः न भवति। किन्तु विधिलिङ्
सार्वधातुकप्रत्ययः सार्वधातुकप्रत्यये परे गणविकरणप्रत्ययः भवति। आशीर्लिङ्ग विषये गणप्रत्ययः न भवति। आदुधातुकप्रत्यये परे किं भवति? गणविकरणप्रत्ययः भवति वा? न भवति। No. बलादि आदुधातुकप्रत्यये परे इट्टागममेव भवति इति भेदाः सन्ति तयोः मध्ये। अतः अत्र उक्तम् आशिषि लोट् इति निर्दिष्टे अर्थे एव लिङ्गकारात् विहिताः प्रत्ययाः आर्धधातुकाः भवन्ति इति। उदाहरणं पश्यतु, पठतु। अस्तेर्भूः that is 2452 इत्यनेन अस् धातोः आर्धधातुके प्रत्यये परे भू आदेशः भवितुमर्हति। अयमादेशः आशीर्लिङ् लकारस्य रूपेषु अपि दृश्यते। यथा अस् धातोः आशीर्लिङ् लकारस्य प्रथमपुरुषस्य रूपाणि भूयात्, भूयास्तां, भूयासुः इति भवन्ति। लिङ्लकार रूपम् अस्धातोः लिङ्लकार रूपाणि किं कानि? अस्धातोः विधिलिङ् रूपाणि भवेत्, भवेतां, भवेयुः। लिङ्लकार रूपाणि न तु भवेत् भवेतां। कथं भवेत् भवेतां भवेयुः भवति? अस्धातोः न तु भूधातोः। अस्धातोः लिङ् रूपाणि कोऽपि। लबेर्, लबेर् याथं, लबेरन्। न न न लबेर् अस्धातुः परस्मैपदी धातुः तस्य लिङ् रूपाणि स्यात्, स्यात्, स्यातां, स्यातां, स्यायुः। स्युः, स्याः, स्यातं, स्यात, स्यां, स्याव, स्याम इति। तत्र स्यात् अस्ति इति धातुः अदादिगणधातुः शप् गणविकरणप्रत्ययः भवति। तस्य लुक् भवति। तेन रूपं स्यात्, स्यातां, स्युः गणविकरणप्रत्ययः भवति। किन्तु आशीर्लिङ् विषये किं भवति? यदा अस्धातोः परः आर्धधातुकप्रत्ययः भवति तर्हि अस्धातोः स्थाने भू इति आदेशं कृत्वा भूयात् इति रूपं यथा भूधातोः रूपं भवति तद्वत् भूयात्, भूयास्तां, भूयासुः इति रूपाणि भवन्ति। अतः द्रष्टुं शक्यते विधिलिङ् रूपाणि स्यात्, स्यातां, स्युः इति आर्धधातुक आशीर्लिङ् रूपाणि भूयात्, भूयास्तां, भूयासुः इति अस्धातोः रूपाणि भिन्नानि एव किल? रूपाणि भिन्नानि एव। भिन्नरूपाणां हेतुः किं? संज्ञा एव हेतुः। विधिलिङ् लकाराणां प्रत्ययः आर्धधातुकसंज्ञकाः, अतः एव रूपाणि स्यात्, स्यातां, स्युः तद् संज्ञानुसारं किञ्चित् कार्यं भवति। तेन स्यात्, स्यातां, स्युः इति रूपाणि। आशीर्लिङ् लकाराणाम् आर्धधातुकसंज्ञकत्वात् तत्र अन्यचित् कार्यं भवति। तत्र भिन्नानि कार्याणि भवन्ति। तेन रूपाणि भूयात्, भूयास्ताम् इति भिन्नानि रूपाणि भवन्ति। धातोः प्रत्ययानां संज्ञा भेदः अस्ति, अतः रूपाणि अपि भिन्नानि। संज्ञानुसारमेव कार्याणि, यानि कार्याणि विधीयन्ते अङ्गस्य तानि प्रत्ययानां संज्ञानुसारं भवन्ति। अतः रूपाणि भिन्नानि। विधिलिङ् रूपाणि स्यात्, स्यातां, स्युः इति, आशीर्लिङ् रूपाणि भूयात्, भूयास्ताम् इति रूपाणि। अतः एतेन ज्ञातुं शक्यते संज्ञायाः महत्त्वं किम् इति। संज्ञानुसारेण एव कार्याणि भवन्ति किल? यदा आर्धधातुकप्रत्ययः भवति तत्र बलादि आर्धधातुकप्रत्ययः चेत् इटागमः भवति।
सेट् धातुः सेट् अस्ति, धातुः अपि सेट्, प्रत्ययः वलादि इट्टः भवति, किन्तु सार्वधातुकविषये तत्र एतावत् न इति। प्रत्ययोः मध्ये, सार्वधातुक अर्धातुक प्रत्ययोः मध्ये ये भेदाः सन्ति तेषाम् अनुसारेणेव अङ्गकार्याणि अपि भवन्ति। सार्वधातुक अपित् ङित्वत् भवति, अतः यदा सार्वधातुकप्रत्ययः पित् भवति तदा एव अङ्गकार्यं भवति, किन्तु आर्धधातुकविषये एतावत् न। यदि प्रत्ययः कित् अथवा ङित् ङित् भवति तदा एव अङ्गकार्यस्य निषेधः भवति। अङ्गकार्यम् अङ्गकार्यसूत्रमस्ति सार्वधातुक आर्धधातुकयोः, सार्वधातुकप्रत्यये अथवा आर्धधातुकप्रत्यये अङ्गस्य कार्यं भवति। किन्तु सार्वधातुकविषये यदा सार्वधातुकप्रत्ययः पित् भवति तदा एव अङ्गकार्यम्। आर्धधातुकविषये यदि आर्धधातुकप्रत्ययः भवति धातोः परः अङ्गकार्यं भवति एव, यदि प्रत्ययः कित् न भवति, ङित् न भवति, ङित् न भवति। तद् इति भेदाः सन्ति। संज्ञानुसारम् अङ्गकार्याणि भिन्नानि, अन्यानि कार्याणि अपि सन्ति, अतः एव रूपाणि भिन्नानि। आर्धधातुकप्रत्यये परे अस्धातोः स्थाने भूधातुः, भ्रूधातोः स्थाने वच् अस्धातोः स्थाने न तु भूधातुः, भू इति आदेशः। आर्धधातुकप्रत्यये परे अस्धातोः स्थाने भू आदेशः, भ्रू धातोः स्थाने वच् आदेशः इति धातु आदेशः भवति। तत् तु सार्वधातुकप्रत्ययविषये न दृश्यते, तत्र कोऽपि नियमः नास्ति, अतः रूपाणि भिन्नानि। अवगम्यते? कर्तरिषप् इति सूत्रम् अस्ति। कर्तरिषप् इति घनविकरणः कदा भवति? सार्वधातुकप्रत्यये एव घनविकरणः भवति, आर्धधातुकप्रत्यये परे घनविकरणः भवति वा? न भवति। अतः एव लकाराणां विभागः अस्माभिः क्रियते सार्वधातुकलकाराः, आर्धधातुकलकाराः इति। सार्वधातुकलकाराः लट् लम् लोट् लिन्, ये लकाराः शेषलकाराः तेषां नाम आर्धधातुकलकाराः इति, किल? अवगम्यते? यस् आर् नो? Yes, जी. कर्तरि शप् पठतु, पठतु गणेश। कर्तरि शप् 3168 इत्यनेन सार्वधातुके प्रत्यये परे अङ्गस्य औत्सर्गिकं शप् विकरणं भवति। आशीर्लिङ् लकारस्य तिङ् प्रत्ययाः आर्धधातुकाः सन्ति, अतः एतेषां विषये अस्य सूत्रस्य प्रसक्ति नास्ति। यथा नास्ति। पश्यतु, एतत् सूत्रं मुख्यसूत्रं कर्तरि शप्। कर्तरि शप् अस्माभिः दृष्टं पूर्वं, किल? कः अर्थः गणेश? कर्तरि शप् सूत्रस्य अर्थः कः? घनविकरण शप् कदा भवति? तस्मात् किं निमित्तं? कोऽपि? पार्वती सार्वधातुके प्रत्यये परे सार्वधातुके प्रत्यये परे प्रत्यये परे शप् विकरण भजयति। सार्वधातुकप्रत्यये परे घनविकरणप्रत्ययः शप् इति प्रत्ययः, तस्य नाम एव घनविकरण इति। घनविकरण इति न तु सूत्रे नाम नास्ति घनविकरण इति। शप् प्रत्ययः भवति, प्रथमगण शप् भवति, न तु प्रथमगण द्वितीयगण इति। शप् भवति। अन्येषु
गणेषु अदादिगण धातूनां विभूत्यादि विवादि तेषां तेषां विषये भिन्न भिन्न प्रत्ययाः सन्ति, किन्तु ये ये धातवः अवशिष्यन्ते तेषामेव सार्वधातुकप्रत्यये एव शप् भवति। अतः एव तस्य नाम भुवादि इति, फस्ट् काञ्जुगेशन् इति। भुवादिगणः इत्युक्ते ये प्रत्ययाः ये धातवः अवशिष्यन्ते धातोः विभजनं कृत्वा धातोः नवमगणेषु विभजनं कृत्वा ये धातवः शेषरूपेण ये धातवः अवशिष्यन्ते ते सर्वे एकस्मिन् गणे ते सर्वे स्वीकृत्य तस्य गणस्य नाम भुवादिः इति उक्तम्। अतः भुवादिगणः इत्युक्ते आकृतिगणः, ओपन् गणः। अतः एव आतिदेशिकधातूनामपि शप् प्रत्ययः भवति। उदाहरणार्थं पश्यतु, यथा गम् धातुः आशीर्लिङ् लकारस्य पश्यतु अत्र गम् प्लस् तिप् दृश्यते किं वर्ड् फैल्? आंशिच् टेस्ट् तत्र लट् लकारविषये उदाहरणार्थं गम् प्लस् तिप् अस्ति। गम् प्लस् लट्, वर्तमाने धातोः परः लट् विधीयते। लटः स्थाने सिप्तस्त इति सूत्रेण लकारस्य स्थाने पुरुषवचन अनुसारं प्रत्ययः भवति। अत्र उदाहरणार्थं तिप् प्रत्ययः प्रथमपुरुषे एकवचन प्रत्ययः भवति धातोः परः। तिप् इति प्रत्ययस्य का संज्ञा? किञ्चित् सार्वधातुकम्, अतः सार्वधातुकसंज्ञा सार्वधातुकसंज्ञा। सार्वधातुकप्रत्यये परे कस्मात् परे? धातोः किल, धातोः परः सार्वधातुकप्रत्ययः अस्ति। अतः सार्वधातुके प्रत्यये परे धातोः परः कर्तरी शप् इति सूत्रेण शप् एव विधीयते। सर्वेषां धातूनां विषये शप् एव विधीयते, किन्तु अन्येषां गणधातूनां विषये अपवादत्वेन, उदाहरणार्थं दिवादिभ्यः शन्, तुदादिभ्यः शः, रुधादिभ्यः श्नम्, तनादिकृभ्यः उः इति अपवादत्वेन गणविकरणप्रत्ययाः विधीयन्ते। औत्सर्गिकप्रत्ययः तु शप् एव। धातोः परः शप् कदा भवति? सार्वधातुके प्रत्यये परे, धातोः परे धातोः परः शप् भवति। तेन एव रूपं भवति गच्छति इति। यदा शिप् प्रत्ययः भवति तर्हि तत्र गच्छ धातोः स्थाने गच्छ इति आदेशं कृत्वा अनन्तरं तेन गच्छति इति रूपं, किल, गच्छति इति रूपम्। गच्छति इति लट्लकार रूपम् अत्र गणविकरणप्रत्ययः शप् भवतु। पश्यतु अत्र गम् प्लस् निच्, उदाहरणार्थं निच् प्रत्ययः, निच् प्रत्ययं योजयित्वा किं रूपं भवति? गमयति अत्र गम् प्लस् शप् प्लस् निच् भवति वा? तप् न भवति। किमर्थं न भवति? निच् आर्धधातुक। सार्वधातुके प्रत्यये कर्तरि शप् धातोः परः शप् भवति। निच् प्रत्ययस्य नाम किम्? आर्धधातुक। आर्धधातुक आर्धधातुकप्रत्यये परे धातोः परः शप् भवति वा? न न भवति। भवति। सार्वधातुके प्रत्यये यदि परः सार्वधातुकप्रत्ययः परः भवति तर्हि एव धातोः परः गणविकरणप्रत्ययः भवति, शप् भवति।
अत्र तु निच् अस्ति। निच् इति प्रत्ययस्य का संज्ञा? आदधातुकः संज्ञा। अथवा शप् कथं भवति? न भवति। निच् प्रत्ययस्य आदधातुक संज्ञत्वम् अस्ति, अतः आदधातुकसंज्ञकत्वात् गम् becomes इति gami. अङ्गस्य गामी भवति, गामी. किन्तु तत्रापि किं भवति? गामी इतां Ikara. रस्व इति इति। रसस्य हा, हितां रसस्य गम् Ikara goes away. न तु इकारः, नो नो आकारस्य रस्व या ह्रस्वादेशः भवति। हितां रस्व इति सूत्रेण इजन्तद विषये गम् धातोः तत्र दीर्घस्य स्थाने रस्वः आदेशो भवति, तेन गमि। नो चेत् गामयति इति रूपं सिद्ध्यति, अशुद्धरूपम्। इदानीं गमि इति किं? सनाद्यन्ताः धातवः इति सूत्रेण गमि शब्दस्य धातुसंज्ञा अस्ति। गमि इति आतिदेशिकधातुः। आतिदेशिक गम् इति उपदेशे उच्यते औपदेशिकधातुः। पाणिनिमहर्षिणा धातुपाठे उक्तः किल गम्, किन्तु गमि उक्तं वा? न उक्तं। धातुपाठे गम्ल इति सूत्रं, गम्ल इति धातुः वर्तते, गम्ल धातुः, तस्य रूपमेव अनुबन्धापनयनं कृत्वा गम् इति रूपं धातुपाठे वर्तते। गम् धातुः औपदेशिक, अतः एव औपदेशिकधातुः भुवादयः धातवः इति सूत्रेण औपदेशिकधातुः। किन्तु गमि वर्तते वा धातुपाठे? न। निष्प्रत्ययं योजयित्वा नूतन रूपं वर्तते धातुः आतिदेशिकधातुषु सनाद्यन्ताः धातवः इति सूत्रेण। अतः एषः यः धातुः नूतनधातुः सिद्ध्यति, वदतु कस्मिन् गणे वर्तते? प्रथमगणे. प्रथमगणे एव। अतः एव उक्तं, मया उक्तं प्रथमगणः आकृतिगणः। ये धातवः नूतनधातवः सिद्ध्यन्ति ते सर्वे प्रथमगणान्तर्भवन्ति इति मन्तव्यः। तेन गम् प्लस् तिप् इदानीं तत् Now रूपम् shop pratyaya. शप् प्लस् इदानीं शब् भवति। सार्वधातुके प्रत्यये परे धातोः गमि इति धातुः वारि गणे वर्तते, अन्तर्भवति, अतः शप् भवति। तेन रूपं गमयति इति किल। तेन रूपं गमि गमे गमय गमयति इति रूपम्। निजन्तरूपं प्रेरणार्थक निच् प्रत्यय निच् गमयति इति रूपम् भवतु। गम् प्लस् इदानीं आशीर्लिङ्ग् विषये रूपं गम् धातोः रूपं किम्? कः प्रत्ययः भवति? प्रथमपुरुष एकवचन प्रत्यय धातोः तिप् प्रत्ययः। तिप् एव किल। गम् इति धातुः आशीर्लिङ्गं, वयम् आशीर्लिङ्ग् न चिन्तयामि। विस्तारेण न दृष्टाः आशीर्लिङ्ग् दृष्टं वा? न न इति विस्तारेण चिन्तयामि। न दृष्टं भवतु। आशीर्लिङ्ग् विषये अपि तिप् भवति, अनन्तरं प्रत्ययस्य किञ्चित् परिवर्तनं भवति। Yahat. पश्यतु, गम् प्लस्, अत्र वदतु गम् प्लस् तिप् प्रत्ययस्य का संज्ञा? गणेशजी वदतु, तिप् प्रत्ययस्य का संज्ञा? आशीर्लिङ्ग् लिङ्ग् प्रत्ययः एव, किन्तु आशीर् अर्थे प्रयुज्यते। आदधातुक आशिषि आशिष्ये लिङ्गकार आशिषि तिप् प्रत्ययः यः वर्तते धातोः परः, तस्य आर्धधातुकसंज्ञा। तेन तिप् प्रत्यये परे शब् भवति वा? No. न भवति। Ardhadhatukam. आर्धधातुकप्रत्यये परे शब् भवति इति सूत्रं नास्ति सार्वधातुकप्रत्यये।
सः गम् प्लस् तिप् ति एव। अत्र प्रत्यये किञ्चित् परिवर्तनं भवति। लिङ् इति ङित् लकारः, तेन यः इकारः दृश्यते प्रत्यये तस्य लोपः भवति। एतत् एकं कार्यं, प्रत्ययकार्यम्। अनन्तरं यासुट् इति आगम आगमः भवति। सुट् इति अन्य आगममपि भवति। सुट् पितोः इति सुट् इति आगम, तस्य रूपं सकारः। यः तत्र सकार कुत्र वर्तते, न तु पदान्ते अन्ते, अतः अनन्त्य इत्युक्ते अन्त्य सकारः, अत्र सकारः अन्ते न वर्तते। अनन्त्य सकारस्य लोपः भवति लिङोऽनन्त्यस्य इति सूत्रेण। तस्य सकारस्य लोपं कृत्वा यात् इति एव रूपं भवति। अतः यात् इति आशीर्लिङ् विषये यात् एव प्रत्ययः, न तु तिप्। तिप् प्रत्ययः एव पूर्वं प्रत्ययस्य परिवर्तनं भूत्वा यात् इति रूपं सिद्ध्यति। कम् प्लस् यात् इदानीं रूपं किम्? गम्या तदेव रूपम्। आशीर्लिङ् लकारस्य रूपं गम् धातोः गम्यात् स्वरमेव, तद्वदेव भूयात्। यात् इति प्रत्ययस्य का संज्ञा? प्रत्ययस्य का संज्ञा? आर्धधातु। आदधातुका। इट्टागमो भवति वा? no no it's not valadi वलादि, न तु वलादि, अतः इट्टागमः न भवति। किन्तु आत्मनेपदप्रत्यये भवति। तत्र यात् न भवति। तत्र सीयुट् आगमेन इति किञ्चित् रूपं सिद्ध्यति, तत्र भवति। धातुः अपि चेत् भवितव्यः, तर्हि प्रत्ययस्य इट् भवति। किन्तु अत्र यात् इति अस्ति, तत्तु वलादि। यद्यपि प्रत्ययः आदधातुकप्रत्ययः, न तु वलादिः, अतः इट् न भवति। अतः एव रूपं गम्यात् इति किल, गम्यात्। कर्तरि शप् इति सूत्रेण घनविकरणप्रत्ययः भवति। तदेव अत्र उक्तं। कर्तरि शप् इति सार्वधातुकप्रत्यये परे औत्सर्गिक शप् विकरणप्रत्ययः घनविकरणप्रत्ययः भवति। किन्तु आशीर्लिङ्गकारस्य तिङ् प्रत्ययानाम् आदधातुकसंज्ञा नास्ति, अतः अस्य सूत्रस्य प्रसक्तिः भवति वा? न। अतः एव उक्तं। पठतु सुरेश। यथा गम्। यथा गम् धातोः आशीर्लिङ् लकारस्य प्रथमपुरुषैकवचनं गम्यात् इत्यत्र गम् धातोः गच् आदेशः न भवति। यतः अयमादेशः इषु गमि यमां चः 7377 इत्यनेन केवलं षित् प्रत्यये परे एव विधीयते। अत्र शप् विकरणं न आगच्छति। अतः अत्र षित् विशिष्टस्य सूत्रस्यापि प्रसक्तिः नास्ति। कदा गम् धातोः स्थाने गच् आदेशः दृश्यते? शिति प्रत्यये परे। षित् प्रत्ययः, यः प्रत्ययः परः भवति, तस्य षित्वम् अस्ति चेत् एव गम् धातोः स्थाने गच्छादेश गच्छ, न तु गच्छ आदेशः। तत्र पश्यतु, तत्रापि इषु गमि यमां चः इति अस्ति किल। तत्र गम् इति धातोः सार्वधातुकप्रत्यये परे शप् भवति। षित् प्रत्ययः परः अस्ति धातोः, गम् धातोः। इषु गमि यमां चः इति सूत्रेण अत्र
चकारः आदेशः भवति कुत्र अत्र स्थानि अनेकानि स्थानि चकारः आदेशः एकालादेशः अलोन्त्यस्य इति परिभाषया परिभाषा अलोन्त्यस्य नीच सर्वे सर्वाः परिभाषाः दृष्टानि एव रुबन्तविषये एकालादेश अलोन्त्यस्य इति सूत्रेण स्थानिनः अन्तिमवर्णस्य स्थाने आदेशः भवति चकार अनन्तरं चेच इति सूत्रेण किं भवति तुक् आगमः भवति तुक्कागमं कृत्वा तुक्कागमः कित्तागमः अतः परः भवति आद्यन्तोट्टकितौ सूत्रेण परः तुक्कागम अस्य अचः अनुबन्धपणयं कृत्वा तकारः एव भवति तुक्कागमः अनन्तरं करिचसूत्रेण क्षम्यतां स्तोस्तनासु अस्ति कृत्वा शुद्धं कृत्वा चकारः करिचसूत्रेण चकारस्य पुनः चकारादेशः भवति तेन गच्छ इति रूपम् न तु गम् धातोः गच्छ इति आदेशः अकारस्य स्थाने एव चकारः आदेशः अनन्तरं चेच सूत्रेण तुक् अनन्तरं श्चुत्वं चर्त्वं कृत्वा गच्छ इति रूपं गच्छति इति अन्ते सिद्ध्यति अवगम्यते अत्र किन्तु एतत् रूपम् आदधातुकविषये भवति वा न भवति किमर्थं न भवति तत्र तु चित् प्रत्ययः नास्ति परः किम् अस्ति गम् प्लस् तिप् एव कुत्र अस्ति षित् अतः गम् एव भवति गम्यात् एव रूपं न तु गच्छ्यात् किल एव अत्र उक्तं शुगमीयमांसः इति सूत्रेण कारादेशः विधीयते गम् धातोः तत्तु आदधातुकविषये न दृश्यते इषुगमीयमांसः सूत्रम् आदधातुकविषये आदधातुकलकारस्य विषये न भवति तत्र सूत्रस्य प्रसक्तिः नास्ति किल अवगम्यते understand all of you this all the points important remember okay next सूत्रम् लिक्ष लिङ्गाशिषि लः परस्मैपदम् लः परस्मैपदं कुत्र अस्ति सूत्रपाठे कुत्र अस्ति प्रथमाध्याये संज्ञासूत्रम् प्रथमाध्याये कुत्र अस्ति अन्तिमपादस्य चतुर्थपादे किल चतुर्थपादस्य किं विशेषणं प्रातिपदिकात् परः किञ्चित् विशेषणं न प्रातिपदिका कुत्र प्रातिपदिकं No, that's so oujas and all will need. तत्तु 4-1 not 1-4 14 bus to 41 bus to conclusion संज्ञा आकडारात् एका संज्ञा आम् एकसंज्ञाधिकरणम् अस्ति प्रथमसूत्रम् अस्ति चतुर्थपादे प्रथमाध्यायस्य चतुर्थपादे प्रथमसूत्रम् आकडारात् एका संज्ञा एकसंज्ञाधिकरणं गीसंज्ञा दृष्टं किल गीसंज्ञा भासंज्ञा परसंज्ञा ह्रस्व लघु गुरु एते संज्ञाः तत्र वर्तन्ते समासः अपि संज्ञा लः परस्मैपदम् इति परस्मैपदम् इति अत्र पश्यतु लः परस्मैपदम् अत्र का संज्ञा विधीयते कस्य संज्ञा विधीयते का संज्ञा कस्य संज्ञा वदतु लः इत्युक्ते लकारस्य षष्ठी विभक्ति इसलिए अतः लकारस्य षष्ठी विभक्ति सूत्रेषु कथं षष्ठी विभक्तेः प्रयोगः भवति
तिंशित् सार्वधातुकम् उदाहरणार्थं तत्र शिंशित् तिंशित् पुनः विभक्तिः उदाहरणम् आद्गुणः वृद्धिरादेश ह्रस्वं लघु दीर्घं गुरु संज्ञासूत्रेषु षष्ठी दृश्यते वा न संज्ञासूत्रेषु प्रथमा विभक्तिः एव भवति संज्ञा एव तत्र दत्तं किल कथं षष्ठी विभक्तिः भवति पञ्चमी विभक्तिः प्रथमा विभक्तिः एव लः इति प्रथमा विभक्तिः लः इति न तु लस्य लः लः इत्युक्ते किम् लकारस्य लकारस्य लः इति लकारस्य स्थाने ये प्रत्ययाः विधीयन्ते चित्तसि चित्तस्त बिप्मस्तिवादयः ते ते तेषां नाम किम् परस्मैपदम् परस्मैपदम् परस्मैपद इति संज्ञा परस्मैपदसंज्ञा विधीयते येषां परस्मैपदसंज्ञा तो कस्य लकारस्य लकारस्य इति केवलं लकारः एव अत्र उक्तं न तु लः इत्युक्ते प्रथम एकवचनं लः नामशब्दवत् प्रातिपदिकं ल तत्र अपि अ इत् वर्णः अतः एव उक्तं मया उक्तं लकार लकार इति केवलं लकार अत्र यद्यपि प्रातिपदिकं ल भवति तत्रापि तत्र प्रातिपदिके यः अकारः विद्यते तत् उच्चारणार्थमेव अकारः उच्चारणार्थमेव अकारः तत्र वर्तते अवगम्यते किं वदामि इति न पश्यतु लः परस्मैपदम् इति सूत्रम् लः परस्मैपदम् इति सूत्रम् तत्र लः इति पदस्य का विभक्तिः प्रथम एकवचनं परस्मैपद का विभक्तिः प्रथम एकवचनं संज्ञासूत्रं किल प्रथमा विभक्ति एकवचनं लः इति प्रथम एकवचनं किं प्रातिपदिकं ल यथा रामः अस्ति रामः पदस्य प्रातिपदिकं किं राम तद्वदेव अत्रापि लः इति प्रथम एकवचनस्य पदमस्ति तस्य प्रातिपदिकं ल तत्रापि यः अकारः ल इत्युक्ते किं लकार प्लस् अ अस्ति किल अत्र अकारः अपि उच्चारणार्थमेव अनुबन्धः एव उच्चारणार्थमेव अकारः प्रयुक्तः अस्ति अत्र किन्तु रूपं लकारः एव केवलं लकारः लस्य इति सूत्रेण अस्माभिः दृष्टं लस्य इति किं लकारस्य कः लकारः दशलकाराः उक्ताः किल लट् लङ् लोट् लिङ् सर्वे सार्वधातुकलकाराः आर्धधातुकलकाराः तेषां स्थाने ये प्रत्ययाः विधीयन्ते तुप्तस्ति तिवादयः प्रत्ययाः तेषां नाम एव परस्मैपदम् अवगम्यते का संज्ञा परस्मैपदसंज्ञा केषां तिबादयानां तिप्रत्ययानां तिप्तस्ति इति प्रत्ययानां संज्ञा ये प्रत्ययाः कुत्र वर्तते लकारस्य स्थाने लादेशः लकारस्य स्थाने ये आदेशाः भवन्ति ते लादेशाः लादेशाः के तिप्तसि सिप्तस्त बिप्स्मस्त आतान्त्य तासातान्तम् ये प्रत्ययाः सन्ति किल तेषां नाम परस्मैपदम् अवगम्यते वा अंडर्स्टैंड Yes. एनी डाउट No. No, ji. Understood. कुत्र अस्ति एतत् सूत्रं प्रथमाध्यायस्य चतुर्थपादे एका संज्ञाधिकार इदानीं वदतु तिबादयः
चिप्तसि चिप्तस्त प्रत्ययानां का संज्ञा परस्मैपदं किल चिप्तसि चिप्तस्त विप्रस्मस् एतेषां प्रत्ययानां नाम परस्मै परस्मैपदम् तर्हि त आतां च तासातां त्वं विद्महि एतेषां नाम किम् आत्मनेपदी एतावत् न उक्तं लः परस्मैपदम् इति परस्मैपद संज्ञा एव दीयते सर्वेषां प्रत्ययानां किल लः परस्मैपदम् इत्युक्ते किम् लकारस्य स्थाने तिवादेशः तिप्तसि इति आरभ्य महिं प्रत्ययपर्यन्तं ये प्रत्ययाः 18 प्रत्ययाः तेषां नाम एव परस्मैपदम् इति परस्मैपदप्रत्ययाः अतः तातां च तासातां विद्महि महिं एतेषां नाम अपि परस्मैपदम् एव किल yes or no logic yes why no yes किन्तु 1400 तत्र तङ्गानो पश्यतु अन्यसूत्रम् अस्ति तङानौ आत्मनेपदं तङ् इति तङ् आन तङानौ आत्मनेपदं सन्धिविच्छेदं कृत्वा तङ् प्लस् आनौ प्लस् आत्मनेपदं तङानावात्मने तङ् प्लस् आन तङानौ तथा रामौ तङानौ आत्मनेपदम् इति सूत्रं द्वितीयसूत्रम् अस्ति तत्र तङानौ आत्मनेपदं तत्र तङ् अस्ति तङ् इत्युक्ते किं त आतां ज ता सा तां द्वं इट्वहि महिङ् इति नवप्रत्ययाः सन्ति किल तेषां नाम किम् आत्मनेपदम् आत्मनेपदम् एतत् सूत्रं कुत्र वर्तते तदर्थमेव मया पृष्टं कुत्र वर्तते आकडारात् एका संज्ञा यद्यपि अत्र लः परस्मैपदं सूत्रेण परस्मैपदसंज्ञा विधीयते सर्वेषां प्रत्ययानां किन्तु द्वितीयसूत्रेण आत्मनेपदानां का संज्ञा क्षम्यतां तङ् प्रत्ययानां का संज्ञा आत्मनेपदसंज्ञा विधीयते अतः कथं संज्ञाद्वयम् अत्र सम्भवति आकारात् एका संज्ञा एकसंज्ञा अधिकारः अस्ति अत्र एकस्य बहुसंज्ञा न भवति एका संज्ञा एव भवति अतः परस्मैपदसंज्ञा तङ् प्रत्ययानां परस्मैपदसंज्ञा न भवति आत्मनेपदसंज्ञा एव भवति उत्सर्गरूपेण लः परस्मैपदम् इति उक्त्वा अपवादत्वेन तङ् प्रत्ययानां परस्मैपदसंज्ञा निषेधः भवति अवगम्यते yes same thing we have seen su adishu asarnasthane padam remember su swadishu asarvanamasthane padam utsupratyaya and subanta we saw in detail yachi bham Yeah, Vasan. pavada swadishu su adi pratyayeshu असर्वनामस्थाने प्रत्ययेषु परेषु प्रातिपदिकस्य का संज्ञा पदम् पदम् इति यकारादि प्रत्यये परे संज्ञा संज्ञा भवति संज्ञा यकारादि भवति। अजादि असर्वनामस्थाने प्रत्यये परे कथं एकस्य पदसंज्ञा अपि न भवति पदसंज्ञा भासंज्ञा न भवति संज्ञाद्वयं न भवति एका संज्ञा एव भवितुम् अर्हति पदसंज्ञा वा अथवा भासंज्ञा यकारादि असर्वनामस्थाने प्रत्यये परे अजादि असर्वनामस्थाने प्रत्यये परे प्रातिपदिकस्य भासंज्ञा एव भवति पदसंज्ञा निषिध्यते तद्वत् अत्रापि सेम् क्लियर् okay yes or no
Yes. Yes. Yeshachi. Yes, so simple. It is not difficult. Tanganu Atmane Padam Vidana. 1/4. Vipravartate 99. Laha Parasmai Padam. Oh, Laha Shashti Vibhakti Atra Uttam. Okay. Shashti eva dattam. Okay. Laha Marut Shashti Shabdavat. ekvat. Marut Shabdavat. Okay. कुत्रचित् दृष्टं लः प्रथमा विभक्तिः भवतु क्षम्यताम् तर्हि लः षष्ठीविभक्ति किं प्रातिपदिकम् Akara. अकार एव Lakara. तत्र अनुबन्धः नास्ति अकारः नास्ति अनुबन्धरूपेण अकारः न विद्यते मरुत् शब्दवत् तथा षष्ठी एकवचनं Marutah. लः इति Lakara. चित्तमि लकारः लकारस्य स्थाने ये प्रत्ययः दीयते ते लः इति उक्तम् अथवा तिङः रस्मैपदम् अकारस्य स्थाने एव तिङ् आदेशः भवति अतः तिङः परस्मैपदम् तङः आत्मनेपदम् कामेश्वरजी भवति पठतु लकारस्य स्थाने विहितानाम् आदेशानां परस्मैपदम् इति संज्ञा दीयते। आवली इयं तिप्तस्जि सिप्तस्त मिप् वस्मस् शत्रु क्वसु लकार प्रत्ययानां स्थाने भिन्नैः सूत्रैः ये आदेशाः विधीयन्ते तेषां सर्वेषां परस्मैपदम् इति संज्ञा भवति। भवतु आवली इवं किं का आवली अस्ति Series like that. लिस्ट् List. लिस्ट् इस् गिवन् तिप्तसि सिप्तस्त मिप् वस्मस् अनन्तरं किम् अस्ति शत्रु अस्ति वसु अपि अस्ति शत्रु वसु एतेषां प्रत्ययानामपि परस्मैपदसंज्ञा कथं परस्मैपदसंज्ञा शत्रुप्रत्ययस्य परस्मैपदसंज्ञा कथं भवति सार्वधातुक शित्वा सार्वधातुकं परस्मैपदसंज्ञा Sarvadhataka. कथं परस्मैपदसंज्ञा The same Ganavikarana will come. No, the next one is Atmanepadam. So, yeah, this one is Tangano Atmanepadam. Tangano, so Ana is there, Shanach. So what Ana is inge Puna. So Shatru will be. Lataha Shatra Shanachau Samasamanadhikarane Shatra Pratyaha Lakarasya Sthane Bhavati. Right? So Shatra Pratyaya comes in the place of Lat. Even future tense also Lataha. So therefore लकारस्य स्थाने विहितानाम् आदेशाः शत्रु अपि लकारस्य स्थाने एव विधीयते द्वितीयसूत्रे लकारस्य स्थाने आन शानच् विधीयते तस्य नाम आत्मनेपदा अतः लकारस्य स्थाने यः प्रत्ययः शत्रुप्रत्ययः विधीयते तस्य नाम किम् आत्मनेपद न भवति आत्मनेपदसंज्ञा तु शानच् प्रत्ययस्य शत्रुप्रत्ययस्य परस्मैपदसंज्ञा first you have to tell shatra comes in the place of lat and lat comes means lat is an adesh akara so shatra is the adesh in the place of lakara so that will not get atmanepadasangya because ano iti shanach prayuktam therefore shatra has to come under parasmaipadasangya only. Is it clear? Yes. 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 Shatra comes in the place of lat
घटः शत्रुशानशो अप्रथमा समानाधिकरणे दट इति सूत्रम् शत्रुप्रत्ययः लकारस्य स्थाने विधीयते लकारस्य स्थाने विहितानाम् आदेशानाम् एव परस्मैपदसंज्ञा तृप्तसि सप्तस इति आदेशः लकारस्य स्थाने भवन्ति शत्रुप्रत्ययस्यापि अतः शत्रुप्रत्ययस्यापि परस्मैपदसंज्ञा वसुप्रत्ययस्यापि वसु कुत्रचित् वर्तते कुत्र इति द्रष्टव्यम् तदपि लकारस्य स्थाने समानमात्मनेपदम् इति तत्र न उक्तम् अतः तस्य अपि परस्मैपदसंज्ञा लकारस्य स्थाने एव वसु प्रत्ययस्यापि चिन्तयामि वसु वसु यथा वसु प्रत्ययान्त तद्वत् भवति इति वसु क्वसुश्च वसुश्च सूत्रम् अस्ति लिट् रिमोट् पास्ट् तस्मिन् अर्थे परोक्षे अर्थे प्रयुज्यते इति चिन्तयामि वसुश्च इति परस्मैपदसंज्ञकः भवति सूत्रेण 3 2 1 It was there. 3 to 1 3 2 1 0. विरोधः परोक्षे चिन्तयामि लिट्टः एव परोक्षे छन्दसि परोक्षे अर्थे भवति वसुश्च छन्दसि लिटः वसुः आदेशः छन्दसि वेदविषये दृश्यते वेदे दृश्यते तस्मिन् अर्थे लिटः छन्दसि लिटः वसु आदेशः लिटः स्थाने वसु आदेशः भवति तस्य परस्मैपदसंज्ञा भवतु अतः एते आदेशाः भवन्ति लकारस्य स्थाने तस्य कति प्रत्ययाः सन्ति कति प्रत्ययाः 11 तेषां का संज्ञा परस्मैपदसंज्ञा परस्मैपदसंज्ञा तेषां परस्मैपदसंज्ञा भवतु वदतु एतादृशाः आहत्य 22 22 द्वाविंशतिः न तु द्वाविंशतिः आदेशाः सन्ति कथं द्वाविंशतिः हौ 22 हौ 22 9 plus 9 18 18 Shatru and Kwasu is there. Shatra Koso Shanach is there One more should be there. and Kanach also is Okay. Kanach Shanach Chanish. Kanach Okay. Kanach there is one pratyaya Kanach Shanach Kanach Uttam Shatra Kanach yes right Yes. Yes. so total 18 plus 4 18 plus 4 22 22. आहत्य टोटल द्वाविंशति प्रत्ययाः सन्ति तेषां नाम किं Parasmaipadam. परस्मैपदम् किन्तु परन्तु एतेभ्यः एकादशानाम् आदेशानां तङ्गानावात्मनेपदं तङ् आनौ तङ्गानौ आत्मनेपदं 1400 इति अग्रिमसूत्रेण आत्मनेपदम् इति संज्ञा विधीयते या एकसंज्ञाधिकारात् प्रकृतसूत्रेण उक्तं परस्मैपदं संज्ञा बाधते तां परस्मैसंज्ञां बाधते तां परस्मैपदसंज्ञां द्वितीया विभक्ति it negates the परस्मैपदसंज्ञा तो तङ्गानौ आत्मनेपदम् इति तेन एकादश प्रत्ययानां तां च शानच् कानच् एतेषां परस्मैपदसंज्ञां बाधते परस्मैपदसंज्ञा एतेषां परस्मैपदसंज्ञा बाध्यते so that's what he says here
अतः अन्ते केवलम् एकादशानाम् आदेशानाम् एव प्रकृतसूत्रेण परस्मैपदम् इति संज्ञा दीयते. Yes, right. So these 11 pratyas All alone. 11 are called Please as remember all Parasmai. these things. All these things point fundamentals. Not forget the fundamentals. Even Suvanta, whatever we have seen, fundamentals. Sandhi, these are all fundamentals. Remember this. Then Tiptas G. Tas tam Tiptasta, Tiptasta Mip Vasmas Tam Atam Ja Ta Atamja, Ja Tasa Tam Dvam Eging Vahi Mahing. Iti not in, Sut. it, It, Tatra in nasti, it vahimahing iti sutrena sarvesham api lakaranam sthane vihitaha tiptas ji siptasta mip vasmas ete nava adeshaha parasmai pada sanyakaha bhavanti anena sutrena अन्येपि नव आदेशाः विधीयन्ते परन्तु तेषां प्रकृतसूत्रेण परस्मैपदसंज्ञां प्राप्तायाम् अग्रिमसूत्रेण एतेषाम् आत्मनेपदम् इति संज्ञा भवति या एकसंज्ञात् अधिकारात् प्रकृतसूत्रेण उक्तां परस्मैपदसंज्ञां बाधते. Yes. These 9 are called as Parasmaipadi. Other Anyepi Nava Adeshaha Vidiyante Parantu Tesham Prakrita Sutrena Parasmaipada Sanyam Praptayam Agrima Sutrena Hitesham Atmanepadam Iti Sanya Bhavati. Ya Yeka Sanya Adhikarat Prakrita Sutrena Uktam Paras. In this I don't understand. Yeka Sanya Adhikarat. Ekat Sanya. Ekasanya Adhikara means that is by a previous sutram, the sanya which is should have been ordained, and the next sutra should the following sutra displays the sanya ordained by the previous by sutra. the first one. Then, because the first sutra, a common sanya is ordained, the next sanya excludes a part of it and gives another sanya. So then only the second following the sutra, whatever sanya it ordained, that holds valid, that holds good. So for that to sanya to ordain, the first sutra must have given a name to it. Having given a name to a sanya, dismissed in the following sutra is this is how you see the Ekasanya Adhikara, that is how it is structured. Sanya, a thing is, Shabda is given a Sanya, in first sutra, and it is dismissed in the second sutra. So that it will not get that Sanya, it will get a Sanya ordained by the second sutra. But here the group of words are given, not only one word, a group of words are given a particular Sanya, Sutram, and the next sutra dismisses a part of those words. Having enjoyed that Sanya, another Sanya is given. Then in that case only, the second, the Sanya that ordained by the second sutra, following sutra, holds good. That's what he says. So, Anena Sutrena, Anya api Nava Adesha, Anya api means Ta Tam Jai Anya, other, there are 9 pratyas, Tesham api Prakrita Sutrena, Parasme Parasanya, Yam Prapta, Yam, even though they also get Parasme Parasanya, they must get. Then only it can be negated. First they should get, then negation is done. Agrima Sutrena, the immediate following sutra, Tesham Atmanes Parasanya Bhavati. Therefore, will it be enjoyed two sanyas? Why not? Sanya ordained by the that is why. Kanikanda Akadaratsan. So Sanya ordained by the previous sutra, Sanya ordained by the following sutra. Therefore, there is overlap. But in other places we have two Sanyas, but here it is not allowed because Eka Sanya Adhikarat, for Prakrita Sutra, the Sanya ordained by this following sutra, successive sutra, that alone holds good, that will negate the Sanya ordained by the previous sutra.
when the Sanya ordained by the following sutram is applicable in Eka Sanya Adhikara, when the Sanya is ordained by the previous sutram. That is important. So that is why Eka Sanya Adhikara. Okay. In other places, two Sanyas are there. Eka Sanya Adhikare, Eka Sanya iti eva adhikara. Tatra Eka Sanya eva vidiyate. Right? Okay. 141 is the sutra number. So under Sutra. which 141, whatever the sutras are coming, that will have the Eka Adhikara. Adhikara. Okay. Having defined Sanya, Agrima Sutre Tasya Sanya Nishidyate. Katham Nishidyate? Akadadeka Sanya iti adhikare सूत्राणि वर्तन्ते अतः द्वितीय सूत्रेण पूर्व सूत्रेण या संज्ञा विद्यते सा निषिध्यते ओके Yes, Ji. लट् लकारस्य स्थाने लटः शत्रुशानचाव प्रथमा समानाधिकरणम् अप्रथमा समानार्थी विच्छेदं कृत्वा शानचौ साञ्चौ अप्रथमा समानाधिकरणे 3 to 124 इत्यनेन विहितः शत्रु इति आदेशः परस्मैपदसंज्ञकः भवति। अनेन सूत्रेण शानच् इति अन्यः आदेशः अपि विधीयते, परन्तु तस्य प्रकृतसूत्रेण परस्मैपदसंज्ञायां प्राप्तायां अग्रिमसूत्रेण आत्मनेपदम् इति संज्ञा भवति, या एकसंज्ञाधिकारात् प्रकृतसूत्रेण उक्तं परस्मैपदसंज्ञां बाधते। Same thing. लटः शत्रु घटः इज षष्ठी विभक्ति लटः शत्रु शानचो अप्रथमा समानाधिकरणे लटकारस्य लटकारस्य स्थाने शत्रु प्रत्ययः शानच् प्रत्ययः च विधीयते स्तः। तत्र शत्रु प्रत्ययस्य का संज्ञा? शानच् इति अग्रिमसूत्रे उक्तं शानच् प्रत्ययस्य आत्मनेपद संज्ञा। लटः स्थाने विधीयमानस्य शत्रु प्रत्ययस्य का संज्ञा भवति? शत्रु एव। अतः शत्रु प्रत्ययस्य परस्मैपद संज्ञा। Okay. लिट् लकारस्य स्थाने क्वसुश्च 3 to 107 इत्यनेन विहितः क्वसुम् इति आदेशः अपि परस्मैपदसंज्ञकः। Yes. अत्र शत्रु प्रत्ययस्य परस्मैपद संज्ञा शानच् प्रत्ययस्य आत्मनेपद संज्ञा विधीयते किल? किं प्रयोजनम्? शत्रु परस्मैपद प्रत्यय means we will Ganavikarana pratyaya will come. Shana also will come. Both are Sarodhatuk pratyaya, Shit pratyaya. Therefore, Ganavikarana will come. It has nothing to do with Parasmaipada Sanya, Atmanepad Sanya. Kartari, Shatru will come in Kartari. Prayoga. Yeah, please tell. Shatru will come in Kartari Prayoga, no? Shanach Karmani. Karmani will come in Karmani Prayoga. Atmanepad. Okay. Yeah. Complete. It's what you're saying is correct. Complete. So Karmani Prayoga usage, we always use Atmanepadam only, no? Exactly. So Shanach will come under, so that's why it is Tadana, Tankana Yes. Atmanepadam. That's correct. Bhava Karmanoho Atmanepadam. Bhave Prayoge, Karmani Prayoge, Dhatoho Paraha Atmanepada Pratyaya Bhavanti. Right? Therefore, Shanach enjoying Atmanepada Sanya. Therefore, in Bhave Prayoga or Karmani Prayoga, when Shanach comes, then Shanach is Sarodhatuka Pratyaya, Bhava Karmanoho, therefore Yak will come. Right? Atmanepada Sanya, therefore, Bhave Atma Karmani Prayoge, Dhatoho Paraha Yak Vidiyate. Yak.
Yak will come. Yes, sir. Therefore, yak will. So in Karmani Prayoga, you can see the implication of this Sanya, Shanach. Not in Shatranta Rupam, Kartari Shatranta Rupam, you don't see that. Like for example, Kam Dhatoho Shatranta Rupam Kim Gachat. Gachat, Gachat, we have gachan. seen. Gachat. Gachat iti bhaviti. Lab Dhatoho Shanach Rupam Kim Lab Dhatoho Atmane Paridhatu. Because it is Atmane Paridhatu, therefore Atmane Paridhatu will come. Right? Yes, Ji. We cannot add any Shatra Pratyaya. Lab Labdhamana. Lab is Anudatangitaha Atmane Padam iti Sutrena Lab Dhatoho Atmane Lab Atmane Paridhatu Ataha Atmane Pada Pratyaha Bhavanti. तत्र लटः शत्रुशानचो प्रथमा समानाधिकरणे इति सूत्रेण शानच् प्रत्ययः भवति. Dhatu is Atmanepada, therefore Atmanepada Pratyaya should be ordained. Therefore Shanach, that is, we can see in Kartari also. So not only in Karmani, Shanach Pratyaya by ordaining Atmanepada Sanya. For Atmanepada Dhatu, lataha, sense of participle, continuous participle, right? That is what Krit is. This Pratyaya, Shatrushanach is continuous participle. For Parasmepadi Dhatu, Shatra Pratyaya. Therefore, for Shatra, Parasmepadi Dhatus will take the Pratyaya. What Pratyaya? Should take Parasmepada Pratyaya. Atmanepadi Dhatus should take Atmanepada Pratyaya. Therefore, we require the Sanya of Atmanepada and Parasmepada Sanya for Atmanepada Sanya for Shanach and Parasmepada Sanya for Shatra. Then only Parasmepadi Dhatu will take Shatra, Atmanepada Dhatu will take Shanach. Otherwise, Shatra, Shanach, present participle when you say, unless you ordain Sanya to you, how will you ordain that to the Dhatus, which are classified as Parasme Padis and Atmanepadis? Understand? Not only Yes, Karmani sir. Prayoga, Dhatavaha Parasme Padinaha Atmanepadinaha iti Vida Santi. Parasme Padinaha Dhatoho Parasme Pada Pratyaya Bhavanti. Atmanepadinaha Dhatoho Atmanepadinaha Dhatoho Atmanepada Pratyaya Bhavanti. यदि धातुः परस्मैपदी भवति तर्हि शत्रु भवति वा शनच् भवति वा शत्रुप्रत्ययस्य परस्मैपदसंज्ञा अस्ति अतः शत्रु भवति. यदि धातुः आत्मनेपदी अस्ति तर्हि आत्मनेपदिनः धातोः आत्मनेपदप्रत्ययः एव भवति. आत्मनेपदप्रत्ययः एव भवति. अतः शत्रुप्रत्ययस्य शानच् प्रत्ययस्य आत्मनेपदसंज्ञा आवश्यकी. अतः संज्ञा अत्र दीयते. शत्रुप्रत्ययस्य परस्मैपदसंज्ञा शानच् प्रत्ययस्य आत्मनेपदसंज्ञा. न तु केवलं कर्मणि प्रयोगे, even कर्तरि प्रयोगे also, right? Since we have dhatus classified as parasmepadi and atmanepadi, parasmepadi will take parasmepada pratyaya. Naha parasmepadam tadattameva parasmepadam iti uktam. Tipta, shri, sitta, sa, vikta, sma, zit. And atmanepada is ta, ja. Right? Okay. Yes, Ji. Yes, sir. Laha, see, can connect two things. We have seen already before. Laha parasmepadam iti pratyayanam nama. लकारस्य स्थाने ये प्रत्ययः विधीयते तेषां नाम परस्मैपदम्. लकारस्य स्थाने विहितानाम् आदेशानां प्रत्ययानां परस्मैपदसंज्ञा. But dhatu is called, this is sanya ordained to the pratyaya. What about the sanya ordained to the dhatu? Where it is given, which sutra? What is the sanya for sutra, for the dhatus? What is the sutra?
Dhato, that was There is no Is, sutram. that is the There is no Adhikara. sutram. No, there is no sutram for Parasmaipadi, Atmanepadi. yeah. There is no sutram. They are not there. भावकर्मणोः आत्मनेपदं शेषात् कर्तरि परस्मैपदम् इति can see भावकर्मणोः आत्मनेपदं शेषात् कर्तरि कुत्र अस्ति मंत्री we have seen in fact all the Atmanepada section. भावकर्मणोः आत्मनेपदं भावकर्मणोः सप्तमी कीदृशी सप्तमी विषय सप्तमी okay सप्तमी means not para सप्तमी not para सप्तमी संगीतायाम और विशेष विशेष सप्तमी भावे प्रयोगे कर्मणि प्रयोगे आत्मनेपद प्रत्ययाः भवन्ति कस्मात् प्रत्ययाः भवन्ति कस्मात् धातोः प्रत्ययानाम् एव संज्ञा अस्ति पर आत्मनेपद आत्मनेपदं परस्मैपदम् इति ते कस्मात् परः भवति धातोः अतः धातोः इति ज्ञातव्यः यद्यपि न उक्तं तथापि ज्ञातव्यः भावे प्रयोगे कर्मणि प्रयोगे धातोः आत्मनेपद प्रत्ययाः भवन्ति कर्तरि प्रयोगे भावकर्मणोः आत्मनेपदं भावे प्रयोगे कर्मणि प्रयोगे धातोः शेषात् कर्तरि परस्मैपदम् इति कर्तरि यस्मात् धातोः आत्मनेपदवृत्तयः तत्तमेव शेषः उक्तात् अन्यः शेषः तेभ्यः धातुभ्यः परस्मैपदप्रत्ययाः भवन्ति कर्तरि धातोः परः परस्मैपदप्रत्ययाः भवन्ति right Yes. so in bhave this is okay now but this sutra also what it tells is what pratyaya will come after the dhatu in bhave prayoga karmani prayoga kartari prayoga right Yes. yes or no Yes. what Yes, sir. pratyayas will come after dhatu in After. bhave prayoga karmani prayoga and kartari prayoga कर्तरि प्रयोगे धातोः परः परस्मैपदप्रत्ययाः भवन्ति प्लीज लिसन केयरफुली भावे प्रयोगे कर्मणि प्रयोगे च धातोः परः आत्मनेपदप्रत्ययाः भवन्ति Atmanepada. now listen कर्तरि प्रयोगे धातोः परः के प्रत्ययाः भवन्ति कर्तरि प्रयोगे Parasmaipada. Parasmaipada. परस्मैपद यदि धातुः आत्मनेपदी भवति तर्हि परस्मैपदप्रत्ययः भवति वा understand my question you follow all of you what is it mean how do you answer them Can you repeat the question? please I will tell in Sanskritam then I will tell in English you answer कर्तरि प्रयोगे धातोः परः complete Parasmaipada. Parasmaipada. परस्मैपदप्रत्ययः भावे Pratyaya. प्रयोगे कर्मणि प्रयोगे च धातोः परः Atmanepada. प्रत्यय किम् उक्तं कर्तरि प्रयोगे धातोः परः Parasmaipada. यदि धातुः आत्मनेपदी भवति तर्हि कुत्र उक्तं परस्मैपदप्रत्ययः इति उक्तं then you have to see then for that dhatu is defined anudatanyatah atmanepad that thing you have to see you have to remember that it's not that you don't know Yeah. anudatanyatah atmanepadam tena atmanepada किम् उक्तं धातोः इति धातौ see that's why I said there is no sanya ordering to the dhatu as parasmaipadi
or Atmanepadi, that what we use, not given by Panini Maharishi. Understand? That's what I started with that question. Where is Parasmepadi Sanya? Atmanepadi Sanya. Padi, I'm not saying Pada. What is If it is Parasmepadi? Atmanepadi means dhatu. Parasmepadin, Atmanepadin, like Karin Shabda. Shabda. Karinshab. Yasya, अथवा यस्मिन्, ये परस्मैपदी आत्मनेपदी, when you say परस्मैपदी, परस्मैपदिनो, परस्मै ये धातवः परस्मै अथवा परस्मै पदप्रत्ययः स्वीकुर्वन्ति तेषां नाम एव परस्मैपदी पदिनः इति. only आत्मनेपदिनः. Okay. So, that is not given by Panini Maharishi. Parasmepadi Atmanepadi is Sanya Vigya based on how Yasmin Dhato Nakarah Uta Anudata Swaraha it's Sanyakah Ti Tasmat means Dhatoho Panchami Tasmat Dhatoho Atmanepada Pratyaha Bhavanti. Therefore we call the Dhatus as Atmanepadi. Understand? This is not a Sanya Ordained to the given to dhatu. the Dhatu. Dhatu, we have got dhatus. Dhatus have got interletters. Nakara is interletter. And then swara bubbles having the swaras and they are also interletters. Then we say nit dhatavaha, anudata it dhatavaha, santi dhatu pate, te tasmat dhatu tebhyaha dhatubhyaha atmane Padapratyaya Bhavanti. Therefore, we call those dhatus as Atmanepadinaha. So, Atmanepada, therefore, Kartari Prayoge, now you see, Kartari Prayoge, Atmanepadinaha dhatu, Atmanepada Bhavanti. Uktam Shakete Kila. You can say, right? Yes. Yeah. Yes. Kartari Prayoga, after Atmanepadi dhatu, Atmanepada Pratyaya will come. In Kartari Prayoga, after a Parasmepadi dhatu, Parasmepada Pratyaya will come. Bhavakarmano Atmanepadam, when you see, irrespective of whatever may be the dhatu, Parasmepadi va Atmanepadi, that is not a Sanya given. Bhavakarmano, in Bhave Prayoga, Karmani Prayoga, dhatoho, Atmanepada Pratyaya eva bhavanti. Understand? Bhavakarmano, by saying, in Bhave Prayoga and Karmani Prayoga, see, previous sutra says, dhatus which are nit dhatus and anudata, it dhatus will take Atmanepada Pratyaya. Other than these dhatus, which will take what Pratyaya? Other than Parasmepada, Sheshat. Okay. Kartari has given. That's why Kartari has given. So this is Utsarga. The next sutra says, Bhava Karmanoho Atmanepada means Bhave Priyaga, Karmani Priyaga Dhatoho. Means Sarvebhyaha Dhatubhyaha. What Pratyaya will come? Pratyaya. Understand? Yes. Everything in proper place, you will understand. Udhatangitaha Atmanepadam iti Utrera Dhatoho, Nit Dhatoho, Anudata Itaha Dhatoho, Atmanepada Pratyaya Bhavanti. Anyebhyaha Dhatubhyaha, Parasmepada Pratyaya Bhavanti. Kartari. This is Kartari. This is Kartari because it is understood. Kartari. Why? Bhava Karmanoho Atmanepadam iti Agrima Sutre Uttam Kila. So, if it is Bhava Karmanoho, Dhatoho Atmanepada Pratyaya, then what about here? What Prayoga it is given here? Here it is not Uttam. Therefore, we have to understand, take it as Kartari. So, Bhava Karmanoho Atmanepada Pratyaya Bhavanti. And Sheshat Kartari, there it is said, very clearly said, Sheshat, whatever dhatus which are not covered here, Sheshat, only two are covered. Sheshat, in Kartari Prayoga, Dhatoho Paraha, Parasmepada Pratyaya Bhavanti. Understand? Yes.
Then what about the next sutra says, whatever may be the dhatus, here there is no distinction given that any dhatus. What will take Atmanepada Pratyaya only in Bhave and Karmani Prayoga. Think about it. Understand, right? Yes, true. Okay. So now you can see the usage of Atmanepada Sanya. This is Sanya Pradesha. Bhava Karmanoho Atmanepadam Anudatangitaha Atmanepadam. Atmanepadam, it is defined. Tangano Atmanepadam. That Atmanepada Sanya is used here. That Pratyaya, the name given to the Pratyayas, and that is the Pratyayas are added after the Dhatu. Similarly, Parasve Pada Sanya. That's Yes. what I asked. What is the purpose of ordaining this Sanya, Parasve Pada Sanya, Atmane Pada Sanya, and therefore Shatra will be Tangana Atmane Padam. Sheshat Kartare Parasve Padam is said. Therefore Shatra will come under Shesha or Shatra Pratyaya. Shatra Pratyaya, therefore it will enjoy Parasve Sanya by Laha Parasve Padam. And Sheshat Kartari Parasve Padam. Therefore, in Kartari we add Shatra Pratyaya after Dhatu. What Dhatu? Dhatus other than this Anudatangitaha Dhatus. If it is Anudatangitaha Dhatu, Atmanepada Pratyaya will come. In the case of Shatra and Shanach, we have to take Shanach. Because Tamanam Atmanepadam, Shanach enjoys Atmanepada Sanya. Therefore, Anudhatangitaha Dhatu Paraha, Shanach Pratyaya Bhavati. And again, Bhava Karmanoho, in Bhave and Karmani Prayoga, Shanach alone will come because Atmanepada, right? As we said for Ting Pratyaya, the same thing we extend for Shatra and Shanach. Is it clear? Yes. Yes. Somewhat clear, huh? Oh, no, very clear. It's clear, Ji. Yeah. Now you continue, please read. Pasu. Now, Pasu, what is this Pasu? Let us see. लिट् लकारस्य स्थाने क्वसुश्च 3-107 इत्यनेन विहितः क्वसुम् इति आदेशः अपि परस्मैपदसंज्ञकः भवति। अनेन सूत्रेण कानच् इति अन्यः आदेशः अपि विधीयते, परन्तु तस्य प्रकृतसूत्रेण परस्मैपदसंज्ञायां प्राप्तायाम् अग्रिमसूत्रेण आत्मनेपदम् इति संज्ञा भवति, या एकसंज्ञाधिकारात् प्रकृतसूत्रेण उक्तां परस्मैपदसंज्ञां बाधते। Pasu Sanya, it's given already, we saw here. Lit Pasuscha iti Sutrena Pasu Ade Pasuscha 32107. Chandasi lit Pasu Adeshaha Bhavati. Litah Stane Pasu Adeshaha Bhavati. Lit Lakara. Pasu Adeshaha Parasme Pada Sanyakaha Bhavati. Litah Stane Pasu Adesha Bhavati. Tangano Atmane Padam iti Rupam. Then लघ परस्मै पदम लकारस्य स्थाने ये प्रत्ययः भवन्ति तेषां नाम परस्मै पदा. Then पशु प्रत्यय not covered by the अग्रिम सूत्र तंगनवात्मने पदम. Therefore what संज्ञा it will take? परस्मै पदम only. Parasmaipada. Tanganavatmane padam doesn't cover kosu. Does it cover? Tang and only ana. Ana is the content of shanach and kanach. Right? Those two pratyas. 9 plus 2, 11. They enjoy atmane pada sanya. What about kosu, which comes in the place of lit lakara, laha lasya sthane, vidiyate, kosu pratyaya, chandasi, vede, veda vishayi. Then kosu pratyaya, will it enjoy atmane pada sanya? No. Therefore it will come under, because it replaces lakara, lit lakara, it will enjoy parasmay pada sanya. It is not stated kosu is pratyaya is parasmay pada pratyaya. Not stated. Don't look for that in the Sutra Pata, you will never get it. Like that, you have to understand the sutras, and therefore this will enjoy Parasmay Pada Sanya. How beautifully it is done. Understand? Lit lakarasya sthane. Lit lakarasya sthane means laha. Then
लकारस्य स्थाने ये प्रत्ययाः विधीयन्ते परस्मैपदी नाम परस्मैपदमिति नाम तङ्गानवात्मनेपदमिति तत्र तङ् प्रत्ययः आन शानच् तथा कार्नच् एते प्रत्ययानां संज्ञा आत्मनेपदम् अस्ति कुसुश्च का संज्ञा परस्मैपदसंज्ञा एव Parasmaipada. not ordained by the Agrima Sutra, therefore it will enjoy Parasmaipada only. Okay. Then this is okay. Sanya Pradesha only. Sanyayaha Prayogaha, usage of Sanya in the Sutra in different places. Just to note this read. परस्मैपदसंज्ञायाः प्रयोगः सिचि वृद्धिः परस्मैपदेषु 7-1 शेषात् कर्तरि परस्मैपदं परस्मैपदानां नलतु सुस्थल तुसनल Nallatus, Ustallatus, then Nalva Maha. I mean, the pratyas according to the thing pratyas. Nal इत्यादिषु atus, us, सूत्रेषु tal atus, a, nal, va, ma. That is these are the pratyas. In the Tal- place of तल तुसु you know the pratyas individually, नल separately. तुसु स्थल Not nal atus, अतुस नल अतुस us. वुस only तल it is Then tal is Madhyama Purusha. Ekavach. Tal तल तुस atus, अतुस तल अतुस a. तुस अनल Not annal, a only. Annal nal will come. Uttama Purusha Ekavachana null. Null व va व मा and ओके pratyas. इत्यादिषु This- सूत्रेषु कृतः अस्ति Sheshat Kartari परस्मैपदसंज्ञा Parasmaipadam just now we saw. Parasmaipada Sangya. Sheshat Kartari Parasmaipada. Litlakare Parasmaipada Pratyayanam. That is Tipta Sipta Samit Pasmas Pratyayanam Stane Ta Sankham. These Pratyas Nalatus Vidiyate Pratyaha Vidiyate. So that it is used Parasmaipadanam Stane Ete. So 9 pratyas are mentioned. These 9 pratyas will replace the 9 pratyas in lit lakara. Replace of 9 parasmaipada pratyas. So sanya, you can see it is used in the sutra. That's what it says. Please read. सूचना येभ्यः धातोः केवलं परस्मैपदस्यैव प्रत्ययाः विधीयन्ते ते धातवः परस्मैपदिनः प्रातिपदिकं परस्मैपदिन् प्रथमा एकवचनं परस्मैपदी इति नाम्ना धातुपाठे परिगणिताः सन्ति धातुपाठे विधीयमानेभ्यः approximately 2000 धातुभ्यः प्रायेण What is 2000 in Sanskrit? 1000 Sahasranamam. Sahasra Dhatubhya. धातुभ्यः प्रायेण शतसहस्रं धातवः इत्युक्ते 55% धातवः परस्मैपदिनः सन्ति 55 Panchashat. What is it? 1100? What did you say? 1100? शतसहस्रं Shatasahasram illiye. शतसहस्र अधिक अधिक Shatadika Sahasra. हाँ, So, among the approximate 2000 dhatus, 1100 dhatus are Parasmai Padis. So, Parasmai Padinaha is not the Edatavaha Parasmai Padinaha Dhatu Pate Padiganitaha. Therefore, Parasmai Padinaha is not a Sanya, but we can use this word Parasmai Padinaha, Parasmai Padi. In Dhatu Pate,
धातुपाठ द्रष्टुं शक्यते परस्मैपदभाषा आत्मनेपदभाषा that धातुपाठ you must be having. You do have, right? धातुपाठ Soft Saukarma copy. publication. Huh? Soft copy I have, Ji. Soft copy. What you Yes, said. Soft Ji. copy. Yeah, hard copy also is good. Yeah. So धातुपाठ that it is given. This have a soft copy or hard copy. If we seeing using it, Yes, Ji. Yes, Ji. stop here. So what the last sutra now we are seeing today? Naha parasmai. Naha parasmaipada. Tangana Atmanepadam, we will see the stars. Om Purnamadav Purnamidham Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Guru Pyo Namaha Harihi Om Dhanyavad. ಧನ್ಯವಾದ ಶಿವಾಜಿ. ಧನ್ಯವಾದ Ji. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶರಣ್ ಜಿ. ಧನ್ಯವಾದಗಳು ಶರಣ್ ಜಿ.